बहु छात्राः सुप्रभातम्। अद्य प्रातःकालीन रमणीयवेलायां संस्कृतवादने संस्कृतकक्षायां भवतां सर्वेषां छात्राणां हार्दिकं स्वागतम् अभिनन्दनं च। प्रियछात्राः, भवन्तः तु सर्वे जानन्ति एव यत् संस्कृतकक्षायां साम्प्रतं संस्कृतसम्भाषणं प्रचलति। अद्य अहं तव समक्षे भारतदेशस्य स्वतन्त्रतादिवसः इति विषयम् अधिकृत्य सम्भाषणं करिष्यामि। सर्वे छात्राः अस्मिन् कार्यक्रमे स्वसहभागितां करिष्यन्ति। शोभनम्। प्रथमं प्रश्नम् अस्ति, प्रणति उत्तिष्ठ, अस्य प्रश्नस्य उत्तरं देहि। अस्माकं देशस्य नाम किम्? अस्माकं देशस्य नाम किम् अस्ति? प्रणति शीघ्रम् उत्तिष्ठ। शोभनम्। प्रणतिः कथयति, अस्माकं देशस्य नाम भारतदेशः अस्ति, अथवा अस्माकं देशस्य नाम भारतवर्षम् अस्ति। शोभनम्, अतीव शोभनं। तिष्ठ। अग्रिमः प्रश्नः अस्ति, अस्माकं देशस्य स्वतन्त्रतादिवसः कदा भवति? अस्माकं देशस्य स्वतन्त्रतादिवसः कदा भवति? वैष्णवी, त्वम् उत्तिष्ठ, अस्य प्रश्नस्य उत्तरं देहि। अस्माकं देशस्य स्वतन्त्रतादिवसः कदा भवति? उत्तिष्ठ। शोभनं। वैष्णवी कथयति, भो गुरुदेव, अस्माकं देशस्य स्वतन्त्रतादिवसः अगस्त मासे 15 दिनाङ्के भवति। शोभनम्, अतीव शोभनं। वैष्णवी किं कथयति? वैष्णवी कथयति, भो गुरुदेव, अस्माकं देशस्य स्वतन्त्रतादिवसः अगस्त मासे 15 दिनाङ्के भवति। शोभनं। तिष्ठ वैष्णवी। अग्रिमः प्रश्नः अस्ति, अस्माकं देशस्य गणतन्त्रदिवसः कदा भवति? कोऽपि छात्रः वक्तुं शक्यते? सर्वे छात्राः जानन्ति एव। वेद, त्वम् उत्तिष्ठ, कथय। शोभनं। वेद कथयति, भो गुरुदेव, अस्माकं देशस्य गणतन्त्रदिवसः जनवरी मासे भवति। जनवरी मासे 26 दिनाङ्के भवति, 26 जनवरी को। शोभनं। तिष्ठ वेद, तिष्ठ। अग्रिमः प्रश्नः अस्ति, भारतदेशः कस्मिन् वर्षे स्वतन्त्रः अभवत्? भारतदेशः कस्मिन् वर्षे स्वतन्त्रः अभवत्? मनीष उत्तिष्ठ, कथय। अस्य प्रश्नस्य उत्तरं देहि। उच्चस्वरेण कथय। शोभनं। मनीषः कथयति, भो गुरुदेव, भारतदेशः 1947 ईस्वीये वर्षे स्वतन्त्रः अभवत्। भारतदेशः कस्मिन् वर्षे स्वतन्त्रः अभवत्? 1947 ईस्वीये वर्षे। 1947 ईस्वी में भारत देश स्वतंत्र हुआ था, अगस्त मास की 15 तारीख को। अतएव 15 अगस्त को प्रतिवर्ष स्वतंत्रता दिवस मनाया जाता है, हर्ष और उल्लास के साथ। शोभनम्। तिष्ठ। अग्रिमः प्रश्नः अस्ति सुजातायाः कृते। सुजाता उत्तिष्ठ, अस्य प्रश्नस्य उत्तरं देहि। इतः पूर्वम् अत्र कस्य शासनम् आसीत्? स्वतन्त्रतायाः पूर्वं भारतदेशे कस्य शासनम् आसीत्? सुजाता उच्चस्वरेण कथय। शोभनम्, अतीव शोभनः। प्रायः सर्वे छात्राः जानन्ति एव यत् स्वतन्त्रतायाः पूर्वं भारतदेशे आङ्ग्लशासकानां शासनम् आसीत्। शोभनं। तिष्ठ सुजाता, तिष्ठ। तो इतः पूर्वम् अत्र आङ्ग्लशासकानां शासनम् आसीत्। अग्रिमः प्रश्नः अस्ति, भारतदेशे आङ्ग्लशासकैः कति वर्षाणि यावत् शासनं कृतम्? आङ्ग्लशासकैः भारतदेशे कति वर्षाणि यावत् शासनं कृतं? कोऽपि छात्रः वक्तुं शक्यते? शोभनं। सुव्रत उत्तिष्ठ, कथय। शोभनं। सुव्रतः कथयति, भारतदेशे आङ्ग्लशासकैः 200 वर्षाणि यावत् शासनं कृतं। लगभग 200 वर्षों तक शासन किया था अंग्रेजों ने हमारे देश के ऊपर। अवगतम्? सुव्रत किं कथयति? सुव्रतः कथयति, भारतदेशे आङ्ग्लशासकैः
द्विशतवर्षाणि यावत् शासनं कृतं। शोभनं। तिष्ठ। अग्रिमः प्रश्नः अस्ति केषां प्रयासैः अस्माकं देशः स्वतन्त्रः अभवत्? केषां प्रयासैः अस्माकं देशः स्वतन्त्रः अभवत्? गरिमा। उत्तिष्ठ कथय च। शोभनं। गरिमा कथयति भारतस्य देशभक्तवीराणां प्रयासैः अस्माकं देशः स्वतन्त्रः अभवत्। गरिमा किं कथयति? गरिमा कथयति देशभक्तवीराणां केषां स्थाने देशभक्तवीराणां प्रयासैः अस्माकं देशः स्वतन्त्रः अभवत्। देशभक्त वीरों के प्रयास से हमारा देश स्वतंत्र हुआ। असंख्य वीरों ने अपना बलिदान दिया। उनके नाम भी नहीं पता है बहुतों के। शोभनम। अग्रिमः प्रश्नः अस्ति संगीतायाः कृते। संगीता उत्तिष्ठ। अस्य प्रश्नस्य उत्तरं देहि। सरलं प्रश्नमस्ति। भारतदेशस्य स्वातन्त्र्यवीराणां नामानि कथय ये स्वप्राणान् अत्यजन्। संगीता उत्तिष्ठ। शोभनं। राष्ट्रपिता महात्मा गांधी। शोभनम्। अन्यानि नामानि? चंद्रशेखर आजादः। अन्यानि नामानि? सुभाषचंद्र बोसः। प्रवीण तुम कथय। शोभनम्। भगत सिंहः। शोभनम्। राजगुरुः रामप्रसाद बिस्मिल। सुखदेवः। शोभनम्। अशफाक उल्लाह खां। शोभनम्। बहवः वीराः सन्ति, असंख्य जनाः सन्ति येन स्वप्राणान् अत्यजन्। शोभनम्। अस्य कृते भारतीय स्वतंत्रता इतिहासस्य अध्ययनं कुरु। शोभनम्। अग्रिमः प्रश्नः अस्ति प्रथम स्वतंत्रता संग्रामः कस्मिन् वर्षे अभवत्? प्रथम स्वतंत्रता संग्रामः कस्मिन् वर्षे अभवत्? संकल्प। उत्तिष्ठ। अस्य प्रश्नस्य उत्तरं देहि। प्रथम स्वतंत्रता संग्राम कस्मिन् वर्षे अभवत्? प्रायः सर्वे छात्राः जानन्ति एव। शोभनं। शोभनं। संकल्प कथयति। संकल्पः किं कथयति? प्रथम स्वतंत्रता संग्रामः 1857 ईस्वी वर्षे अभवत्। प्रथम स्वतंत्रता संग्राम 1857 ईस्वी में हुआ था। शोभनम। प्रथम स्वतंत्रता संग्रामः 1857 ईस्वी वर्षे अभवत्। शोभनम। अग्रिमः प्रश्नः अस्ति अतीव सरलः। राष्ट्रपिता कः कथ्यते? राष्ट्रपिता कः कथ्यते? उपमन्यु। उत्तिष्ठ। संस्कृत भाषायां कथय। शोभनम्। महात्मा गांधी राष्ट्रपिता कथ्यते। उपमन्यु किं कथयति? उपमन्युः कथयति राष्ट्रपिता महात्मा गांधी कथ्यते। कः स्थाने महात्मा गांधी? शोभनम्। सः केन माध्यमेन देशं स्वतन्त्रं कर्तुम् इच्छति स्म? कथय। उत्तरं देहि। प्रकल्प। उत्तरं देहि। शोभनं। प्रकल्पः कथयति महात्मा गांधी सत्य अहिंसा माध्यमेन देशं स्वतन्त्रं कर्तुम् इच्छति स्म। महात्मा गांधी केन माध्यमेन? सत्य अहिंसा माध्यमेन देशं स्वतन्त्रं कर्तुम् इच्छति स्म। शोभनम्। अतीव शोभनं। तिष्ठ। अग्रिमः प्रश्नः अस्ति गांधी महोदयेन संचालितानि आंदोलनानि कानि सन्ति? गांधी महोदय ने कौन कौन से आंदोलन चलाए थे? वैष्णवी। उत्तिष्ठ कथय। उत्तरं देहि। शोभनम्। वैष्णवी कथयति भारत छोड़ो आंदोलनम। शोभनम्। असहयोग आंदोलनम। अतीव शोभनम्।
नमक सत्याग्रह आंदोलनम अतीव शोभनम। प्रवीण त्वं किं कथयसि? उच्चस्वरेण कथय। शोभनम सविनय अवज्ञा आंदोलनम। शोभनम। तो गांधी महोदयेन संचालितानि आंदोलनानि सन्ति। के सन्ति? असहयोग आंदोलनम, सविनय अवज्ञा आंदोलनम, दांडी मार्च, नमक सत्याग्रह आंदोलन, भारत छोड़ो आंदोलनम। शोभनम। तिष्ठ। अग्रिमः प्रश्नः अस्ति, वयं कथं सौभाग्यशालिनः? चिन्तय तत्पश्चात् कथय। अस्य प्रश्नस्य उत्तरं देहि। स्वमनसि चिन्तय, वयं कथं सौभाग्यशालिनः? शोभनम। सुव्रत कथय। शोभनम, अतीव शोभनम। सुव्रतः कथयति, वयं सौभाग्यशालिनः यतः मया, शोभनम, मया स्वतंत्र भारते जन्म लब्धम। वयं सौभाग्यशालिनः यतः मया स्वतंत्र भारते जन्म लब्धम। परतंत्रतायाः कष्टानि न दृष्टम। शोभनम, अतीव शोभनम। अतीव शोभना वार्ता आसीत् संस्कृत संभाषण माध्यमेन। अस्य संभाषण कार्यक्रमस्य समापनं करिष्यामि एकेन पद्येन। डॉक्टर चंद्रभानु त्रिपाठी महोदयस्य पंक्तयः सन्ति कि भारतवर्षं राष्ट्रं जीव्यात् चिरकालं स्वाधीनं। भारतवर्षं राष्ट्रं जीव्यात् चिरकालं स्वाधीनं। ओ सन्मित्रं भूयाच्च समृद्धं जीयात् शत्रुविहीनं। भारतवर्षं राष्ट्रं जीव्यात् चिरकालं स्वाधीनं। ओ सन्मित्रं भूयाच्च समृद्धं जीयात् शत्रुविहीनं। हिमगिरिरस्य किरीटो मौले अरुणकिरणवनमाली। ओ करकल्लोलैर्जलधिर्विलसति पादान्तप्रक्षाली। ओ सरितो वक्षसि धाराविन्ध्यो ओ भाति मेखलामानम्। ओ पल्लवलसिता निविडवनाली ओ रुचिरम् अतिरमणीयम्। तो आस्ते कविकुलमस्य मनोरम रूपवर्णने लीनम्। ओ भारतवर्षं राष्ट्रं जीव्यात् चिरकालं स्वाधीनम्। भारतवर्षं राष्ट्रं जीव्यात् चिरकालं स्वाधीनं। चिरकालं स्वाधीनम्। अस्माकं देशस्य अयं स्वतन्त्रता चिरकालं यावत् जीव्यात् इत्येव कामना अस्ति। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।